भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे सीरं च मे लयश्च मे हरदं च मे मृदं च मे लक्ष्मं च मे नादं च मे जीवादुश्च मे दीर्घायत्वं च मे विघ्नं च मे फलं च मे सुखं च मे शयनं च मे सुषा च मे सुजनं च मे ऊर्च मे सुहृदा च मे वयश्च मे रसश्च मे हृदं च मे मृच मे सद्भिश्च मे सतेजश्च मे प्रशश्च मे वृष्टिश्च मे चैत्रं च मौद्भग्यं च मे रयश्च मे रागश्च मे पुष्पं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोगश्च मे पूर्णं च मे पूर्णकरं च मे क्षितिश्च मे कूजभाश्च मे अन्नं च मे क्षुच्च मे बृहश्च मे यवाश्च मे नाशाश्च मे तिलाश्च मे उद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुरा